रामकृष्ण हरी मंडळी आपल्या या भक्तीमय वातावरणात मराठी भक्ती या युट्यूब चॅनल मध्ये आपले मनापासून स्वागत आहे वसते लक्ष्मी सरस्वती कर प्रभाते करदर्शनम् भूमिमण्डले समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे श्री गणपति वंदन महाकाय वक्रतुण्डमहाकाय सूर्यकोटीसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्री सरस्वती वंदन या हार तुषारहारहव या शुभ्रवस्त्रामृता या वरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभुतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निशेष्यजाड्यापहा श्रीविष्णुवन्दन् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् श्रीकृष्णवन्दन् मूकं करोति वाचालम् पङ्गुं लङ्घयते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः श्री श्रीरामवण्डन् माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्व मे राम नान्यं जाने नैव जानै न जाने श्रीगुरुवन्दन् गुरुर्ब्रह्मा गुरु गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात्परब्रह्म तस्मै श्रीगुरवे नमः ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमत्स्यादिलक्षम् एकं नित्यं विमलमचलं सर्वधिस्साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तन्नमामि श्रीहनुमानवन्दन् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् पातात्मजं मानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये श्री वंदन या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु देवी रूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः नमो दिव्य महादेव्य महा शिवाय नमः नमः प्रकृत भद्रायै नियतः प्रणतः स्मता गणनाथ सरस्वती रविशुक्र बृहस्पति स्मरे नित्यम् महापातकनाशनम् सूर्यवन्दन् आदित्यस्य नमस्कारम् ये कुर्वन्ति दिने दिने जन्म्तरसहसू दारिद्रोपजाते अकालमृत्युहरण सर्व्यानाशनम सूर्यपदोदक तीर्थ जठरे धारायाम्य ॐ रवये नमः ॐ सूर्याय नमः ॐ भानवे नमः य नम ओ मः ॐ श्रीसवित्रसूर्यनारायणाय नमः अनेकसूर्यनमस्काराख्येन कर्मणा भगवान् श्रीसवितृसूर्यनारायणाः प्रियन्तां नमः गङ्गास्मरण् गङ्गे च यमुने चैव गोदावरिसरस्वती नर्मदे सिंदु कावेरी, नर्मदेरी सिंधू कावेरी सरस्वती गोदावरी अशा सर्व मंगलकारी पवित्र नद्यांच्या पाण्यानं शरीर व मनाची शुद्धी होते म्हणून स्नान करण्यापूर्वी या नद्यांचं स्मरण करावं सर्व मंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सर्व मंगल गोष्टीतील मांगल्याला कारणीभूत असलेल्या सर्व इच्छित गोष्टी साधून देणाऱ्या व शरण जाण्यास योग्य अशा शिवपत्नी देवी नारायणीला वंदन या श्लोकात केलेला आहे श्री गायत्री मंत्र ओम भूर्भुव स्व तत्सवितुर्वरेण्यम भर्गो देवस्य धी ीधिो नः प्रचोदया भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो नः प्रचोदया ॐ भूर्भुव स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्